शृणोषि कश्चिद्ध्वनिरुत्थितोऽयम् मृदङ्गभेरीपटहानकानां वेदध्वनिं शिक्षितभूसुराणां शृणोषि भद्रे कुरु सुप्रभातम्। शृणोषि भद्रे ननु शङ्खघोषम् वैतालिकानां मधुरं च गानम्। शृणोषि मातपिककुक्कुटानां ध्वनिं प्रभाते कुरु सुप्रभातम्। मातर्निरीक्ष्य वदनं भगवान् शशाङ्को लज्जान्वितः स्वयमहो निलयं प्रविष्टः। द्रष्टुं त्वदीयवदनं भगवान् दिनेशो ह्यायाति देवि सदनं कुरु सुप्रभातम्। पश्या।